भगवते वासुदेवाय। श्रीशुक उवाच इति भागवतः पृष्टः क्षत्रावार्तां प्रियाश्रयां प्रतिवक्तुं न चोत्सेह औत्कण्ठ्यात् स्मारितेश्वरः। यः पञ्चहाजनो मात्रा प्रातराशाय याचितः तन्नैच्छद्रजयन् यस्य सपर्यां बाललीलया स कथं सेवया तस्य कालेन जरसङ्गतः। पृष्टो वार्तां प्रतिब्रूयाद्भर्तुः पादावनुस्मरन् स मुहूर्तमभूत्तूष्णीं कृष्णाङ्घ्रिसुधया भृशं तीव्रेण भक्तियोगेन निमग्नः साधु निर्वृतः। पुलकोद्भिन्न सर्वाङ्गो मुञ्चन्मीलदृशा शुचः पूर्णार्थो लक्षितस्तेन स्नेहप्रसरसम्प्लुतः। शनकैर्भगवल्लोकान् नृलोकं पुनरागतः विमृज्य नेत्रे विदुरं प्रत्याहोद्धव उत्स्मयन्। उद्धव उवाच कृष्णद्युमणिनिं लोचे गीर्णेष्वजगरेणः किन्नु नः कुशलं ब्रूयां गतश्रीषु गृहेष्वहम्। दुर्भगो बत लोकोऽयं यदवो नितरामपि ये संवसन्तो न विदुर्हरिं मीना इवोडुपम्। इङ्गितज्ञाः पुरुप्रौढा एकारामाश्च सात्वताः सात्वता वृषभं सर्वे भूता वासममं सता। देवस्य मायया स्पृष्टा ये चान्यदसदाश्रिताः भ्राम्यते धीर्न तद्वाक्यैरात्मन्युक्तात्मनो हरौ प्रदर्श्यातप्ततपसामवितृप्तदृशान् नृणाम् आदायान्तरथाद्यस्तु स्वबिम्बं लोकलोचनम्। यन्मर्त्यलीलौपैकं स्वयोगमायाबलं दर्शयता गृहीतम् विस्मापनं स्वस्य च सौभगर्धेः परं पदं भूषणभूषणाङ्गम्। यद्धर्मसूनोर्बत राजसूये निरीक्ष्य दृक्स्वस्त्यजनं त्रिलोकः कार्ष्ण्येन चाद्येह गतं विधातुरर्वाक्श्रितौ कौशलमित्यमन्यता। यस्यानुरागप्लुतः सरासलीलावलोकप्रतिलब्धमानाः व्रजस्त्रियो दृग्भिरनुप्रवृत्तधियोऽवतस्थुः किल कृत्यशेषाः। स्वशान्तरूपेष्वितरैः स्वरूपैरभ्यर्द्यमानेष्वनुकम्पितात्मा परावरेशो महदंशयुक्तो ह्यजोऽपि जातो भगवान् यथाग्निः। मां खेदयत्येतदजस्य जन्म विडम्बनं यद्वसुदेवगेः व्रजे च वासोरिभयादिव स्वयं पुराद्व्यवात्सीद्यदनन्तवीर्यः। दुनोति चेतस्मरतो ममैतद्यदाह पादावभिवन्द्यपित्रोः ताताम्बकं साधुरुशङ्कितानां प्रसीदतं नो कृतनिष्कृतीनाम्। को वा अमुष्याङ्घ्रिसरोजरेणुं विस्मर्तुमीशीतपुमान् विजिघ्रन् यो विस्फुरद्भ्रूविटपेन भूमेर्भारं कृतान्तेन तिरश्चकार। दृष्टा भवद्भिर्ननु राजसूये चैद्यस्य कृष्णं द्विषतोऽपि सिद्धिः। यां योगिनः संस्पृहयन्ति सम्यग्योगेन कस्तद्विरहं सहेता। तथैव चान्ये नरलोकवीराय आहवे कृष्णमुखारविन्दम् नेत्रैः पिबन्तो नयनाभिरामं पार्थास्त्रभूताः पदमापुरस्य। स्वयं त्वसाम्यातिशयस्त्यधीश स्वाराज्यलक्ष्म्याप्तसमस्तकामः बलिं हरद्भिश्चिरलोकपालैः किरीटकोट्येडितपादपीठः। तत्तस्य कैङ्कर्यमलं हृदान्नो विग्लापयत्यङ्गयदुग्रसेनम् तिष्ठन्निषण्णं परमेष्टिधिष्ण्येऽन्यबोधयद्देव निधारयेति। अहो बकीयं स्तनकालकूटं जिघांसयापाय यदप्यसाध्वी लेभे गतिं धात्युचितान् ततोऽन्यं कं वा दयालुं शरणं व्रजेम। मन्ये सुरान् भागवतांस्त्यधीशे संरम्भमार्गाभिनिविष्टचित्तान्
ये संयुगे चक्षततार्क्ष्यपुत्रमंसे सुनाभाजुधमापतन्तम् वसुदेवस्य देवक्याञ्जातो भोजेन्द्रबन्धने चिकीर्षुर्भगवानस्याः शमजेनाभियाचितः ततो नन्दव्रजमितः पित्रा कंसाद्विबिभ्यता एकादश समास्तत्र गूढार्चिः सबलो वसत् परीतो वत्सपैर्वत्सांश्चारयन् व्यहरद्विभुः यमुनोपवने कूजद्विजसङ्कुलिताङ्घ्रिपे कौमारीन् दर्शयंश्चेष्टां प्रेक्षणीयां व्रजौकसाम् रुदन्निव हसन्मुग्धबालसिंहावलोकनः स एव गोधनं लक्ष्म्या निकेतं सितगोवृषम् चारयन्ननुगान् गोपान् रणद्वेणुररेरमत् प्रयुक्तान् भोजराजेन मायिनः कामरूपिणः लीलया व्यनुदत्तांस्तान् बालः क्रीडनकानिव विपन्नान् विषपानेन निगृह्य भुजगाधिपम् उत्थाप्यापाययद्गावस्तत्तोऽयं प्रकृतिस्थितम् अयाजयद्गोसवेन गोपराजन् द्विजोत्तमैः वित्तस्य चोरुभारस्य चिकीर्षन् सद्व्ययं विभुः वर्षतीन्द्रे व्रजः कोपाद्भग्नमानेति विह्वलः गोत्रलीलातपत्रेण त्रातो भद्रानुगृह्णता शरच्छशिखरैर्मृष्टं मानयन् रजनीमुखम् गायन् कलपदं रेमे स्त्रीणां मण्डलमण्डनः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे विदुरोद्धवसंवादे द्वितीयोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।